ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಇದು ವಿಶೇಷ ಗುರುವಾರ ಏಕೆಂದರೆ ಇದು ಸಿದ್ಧಿಯೋಗದ ಗುರುವಾರ ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ಗುರು ದತ್ತಾತ್ರೇಯರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವು ಸಕಲ ಕಾರ್ಯಸಿದ್ಧಿಯನ್ನು ಮಾಡುತ್ತದೆ ಧನಸಿದ್ಧಿ ಮಾಡುತ್ತದೆ ಮನಸ್ಸಿನ ಕಿರಿಕಿರಿಗಳೆಲ್ಲ ದೂರವಾಗುತ್ತವೆ ಮತ್ತು ಆಪತ್ತುಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ವಿಶ್ವರೂಪದ ಬಗ್ಗೆ ಇಲ್ಲಿ ಹೇಳಲಾಗಿದೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಚ ಚೂತು ವಿಭಕ್ತ ಚಿತ ಭೂತಭರ್ತೃ ತಜ್ಞೇಯಂ ಗ್ರಸಿಷ್ಣು ಪ್ರಭವಿಷ್ಣು ಚ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಅದು ಒಂದೇಯಾದದ್ದಿದ್ದರೂ ಸರ್ವಭೂತಗಳಲ್ಲಿಯ ವಿಭಕ್ತವಾದದ್ದಾಗಿ ತೋರುತ್ತದೆ ಎಲ್ಲಾ ಭೂತಗಳನ್ನು ಪೋಷಿಸುವಂಥದ್ದು ಸಂಸಾರ ಮಾಡುವಂಥದ್ದು ಉತ್ಪನ್ನ ಮಾಡುವಂಥದ್ದು ಎಂದು ತಿಳಿಯಬೇಕು ಅನ್ನುವುದು ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಭಕ್ತರೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ದತ್ತಗುರುಗಳೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿ ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ सिद्धाय नमः ॐ विष्णुदत्ताय नमः ॐ सिद्धाय नमः ॐ विष्णुदत्ताय नमः ॐ सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री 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 सिद्धाय नमः ॐ विष्णुदत्ताय नमः ॐ सिद्धाय नमः ॐ विष्णुदत्ताय नमः ॐ सिद्धाय नमः ॐ विष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय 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 नमः ॐ सिद्धाय नमः ॐ विष्णुदत्ताय नमः ॐ सिद्धाय नमः ॐ विष्णुदत्ताय नमः ॐ सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय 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 नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय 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 नमः ॐ श्री सिद्धाय नमः श्री विष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय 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 नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय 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 नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय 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 नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय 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 नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय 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 नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्री विष्णुदत्ताय नमः ॐ श्री सिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः ॐ श्रीविष्णुदत्ताय नमः ॐ श्रीसिद्धाय नमः